प्रमाणैः अर्थस्य परीक्षणं कुर्वन्ति भवन्तः खलु? आम् सर्। प्रमाणैः अर्थपरीक्षणं न्यायः इति कुत्र अस्ति? न्यायभाष्ये। समीचीनं। न्यायभाष्यस्य कर्ता कः? वात्स्यायनः। समीचीनम्। अस्तु भोः, तत्र विद्या पराविद्या अपराविद्या इति आदौ कल्पिता खलु? आम् आम्। पूर्वं तु अस्माकं विद्यावारिधिः इति उच्यते किल? आम्। यदा अस्माभिः शोधकार्यं सम्पाद्यते तदानीम् अस्माकं टैटल् भवति, उपाधिः भवति, विद्यावारिधिः इति खलु? तर्हि विद्याविषये तु अस्माभिः विद्यायाः तत्र भेदद्वयं, पराविद्या अपराविद्या इति उच्यते किल? आम्। पराविद्या इत्युक्ते? पराविद्या नाम आत्मविद्या। समीचीनं। यया अक्षरम् अधिगम्यते सा परा इति उच्यते। अक्षरं ब्रह्म, आत्मविद्या अध्यात्मविद्या एवं वक्तुं शक्यते। अपराविद्या इत्युक्ते? अपराविद्या नाम इदानीं लोके उपयुज्यमाना विद्या। तथा उच्यते वा? वेदाः वेदाङ्गानि उच्यन्ते वा? न, तत्रापि इदानीं कर्मकाण्डस्य अपराविद्या इति एवमस्ति वा? अस्तु, सामान्यतया एकत्र पठितं मया तथा। अस्तु अस्तु अस्तु। तर्हि भवतां पाठ्यक्रमः यः वर्तते तत्र अयं विषयः वर्तते, वैदिक लौकिक दर्शन वाङ्मयम् इति एकः विषयः वर्तते इत्यतः अयं विचारः तत्र आगच्छति इत्यतः अयं विचारः उपस्थापितः। तत्र वैदिकदर्शनेषु वैदिकदर्शनानां तत्र आस्तिकदर्शनम् इत्यपि व्यवहारः वर्तते। लौकिकदर्शनम् इत्युक्ते अवैदिकदर्शनम् इति अर्थः नास्ति। अवैदिकानि दर्शनान्यपि सन्ति, नास्तिकदर्शनानि। सामान्यतः अस्माभिः वैदिकदर्शनम् इत्युक्ते आस्तिकदर्शनम् इति उच्यते। आस्तिकदर्शनानि षट्, नास्तिकदर्शनान्यपि षट्। त्रीणि दर्शनानि पुनः बौद्धाः ये सन्ति तेषाम् अवान्तरभेदाः चत्वारः परिकल्पिताः सन्ति। आहत्य षट्सङ्ख्याकानि आस्तिकदर्शनानि, षट्सङ्ख्याकानि नास्तिकदर्शनानि। एवम् अस्माकं तदतिरिक्तानि लौकिकानि पुराण इतिहास काव्यादीनि अनल्पानि सन्ति। अतः अस्माकं संस्कृतवाङ्मयस्य सीमानिर्धारणम् अथवा लिमिटेशन्स् कर्तुं वयं न प्रभवामः। तावद् विशालम् एवं तत्रैव द्वितीये खण्डे समीक्षात्मकम् अध्ययनम् इति विषयः वर्तते। तदग्रे मात्रका सम्पादनं, पाठसमीक्षात्मकम् अध्ययनं, पाठसमालोचना, टेक्स्चुअल क्रिटिसिजम, रिव्यू, अध्ययनम् इति एतावत् प्रस्तुति क्रियन्ते। सम्यक् श्रूयते खलु नवीना? आम् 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 श्रूयते सर्। अस्तु। दृश्यते वा? आम् दृश्यते। सुस्पष्टं दृश्यते खलु? आम् आम् दृश्यते, सम्यक् एव दृश्यते। अस्तु, कति संख्याकाः अभवन् इति अहं न जानामि। इदानीं प्रायः अधिकाधिकाः समागताः स्युः। इतः परं समयाकर्तुं नाहम् इच्छामि इत्यतः प्रकृतं विषयं स्पृशामि। ह्यः अस्माभिः गुरुशिष्यपरम्परायाः विषये विस्तरेण चर्चा कृता आसीत्। गुरुशिष्यपरम्परा इदानीं नष्टप्राया वर्तते। सम्प्रति गुरुशिष्यपरम्परा तत्र तत्रैव विरलतया द्रष्टुं शक्यते। आधुनिकधारायाम् इदानीं सर्वेपि शास्त्राध्ययनं कुर्वन्तः
सन्ति। आधुनिकेषु विश्वविद्यालयेषु अधिकाधिकाः अध्ययनं कुर्वन्ति। बह्वीनां पाठशालानां द्वाराणि पिहितानि वा भान्ति। पाठशालानां समुद्धारोऽपि तत्र तत्र प्रचलति। यद्वा भवतु, गुरुशिष्यपरम्परायां तत्र शिक्षणविधिः, अध्यापनविधिः यः आसीत् सः विधिः मौखिकः आसीत्। ओरल मेथड अथवा डायरेक्ट मेथड इति उच्यते। आचार्य पूर्वरूपम् अन्तेवास्युत्तररूपं विद्या सन्धिः प्रवचनं सन्धानं। भवन्तः जानन्ति, मुखामुखि शिक्षणम् आसीत् तदानीं। तर्हि तत्र उच्यते किल, अन्ते वसति इति अन्ते वासी इति। रेसिडेन्शियल् एजुकेशन सिस्टम अथवा आवासीय शिक्षा प्रणाली गुरुकुलेषु आसीत्। तर्हि कंठस्थीकरणमुखेन सः शास्त्राणि अधिगच्छति स्म। मातृका संपादनम् इति यः विचारः वर्तते, मैनुस्क्रिप्ट इति उच्यते, हस्तलिखितम् अथवा ताडपत्रेषु निर्मितानि यानि भवन्ति, ताडपत्रेषु वा भोजपत्रेषु वा शास्त्रीयाः विचाराः लिपिबद्धरूपेण, यां कामपि लिपिम् आश्रित्य लिपिबद्धरूपेण प्रस्तुति कुर्वन्ति चेत् ताः एव मातृकाः इति उच्यन्ते। परन्तु पूर्वं मौखिकी परंपरा आसीत् इत्यतः गुरुणा संग्रहेण उक्तं वा विस्तरेण उक्तं वा शिष्यः यथामति स्वीकरोति स्म। यथामति स्वीकरोति इत्युक्ते क्वचित् गुरुणा यदपि उक्तं तत्सर्वं यथावत् सः स्वीकरोति इति वक्तुमपि न शक्यते। क्वचित् गुरुः संग्रहेण वदति चेत् शिष्यः तस्य विश्लेषणं कर्तुं क्वचित् प्रभवति स्म, क्वचित् न प्रभवति स्म। एवं गुरोः भाषा अथवा प्रतिपादन या शैली वर्तते, सा शैली संश्लेषणात्मिका, क्वचित् विश्लेषणात्मिका, क्वचित् संग्रहेण प्रतिपादयति स्म, उपस्थापयति स्म शास्त्रीयान् विचारान्, क्वचित् विस्तरेण प्रस्तुति सदृष्टान्तं प्रस्तुतीकरोति स्म। एवं शिष्योऽपि तान् विचारान् पौनःपुन्येन अभ्यासं कृत्वा कंठस्थीकृत्य चिरं चित्ते संस्थापयति स्म। एवञ्च कंठस्थीकरणविधिः, मौखिकविधिः इति इत्यादयः विधयः तदानीं प्रसिद्धाः आसन्। लेखनपरम्परा प्राचीनकाले अत्यन्तं न्यूना एव आसीत्। सामान्यतः लिपिशालाः भवन्ति स्म। लिपिशालासु लिपिकाराः भवन्ति स्म। लिपिकाराः इदं कार्यं कुर्वन्ति स्म। अथवा क्वचित् गुरुणा उक्तं सर्वमपि छात्राः क्वचित् ताडपत्रेषु भोजपत्रेषु लिखन्ति स्म। परन्तु नियमितरूपेण, व्यवस्थितरूपेण, औपचारिकरूपेण लेखनपरम्परा अस्माकं गुरुकुलप्रणाल्यां नासीत्। पुनश्च तत्र लिखितानां विभिन्नासु लिपिषु लिखितानां मातृकारूपेण स्थितानां ग्रन्थानां एकरूपता सम्पादनं च अत्यन्तं कष्टसाध्यं कार्यमासीत्। जातम्। एते हस्तलिखितानां मातृकाणां तत्र वस्त्रेषु वा ताडपत्रेषु वा भोजपत्रेषु वा लिखितानां मातृकाणाम् अध्ययनं क्लेशाय कल्पते स्म। किमर्थम् इत्युक्ते मातृकासु एकरूपता नासीत्। एकैकत्र प्रकाशिता, एकैकत्र लिखिता मातृका एकैकरूपेण आसीत्। पुनः लिपिरपि समाना नासीत्। देशकाल परिस्थित्यनुरूपं तत्र लिपिषु भेदः, तत्र लेखेषु भेदः दृश्यते स्म। अनेन मुद्रणावसरे बहु कष्टं भवति स्म। मूलपाठः कः, शास्त्रीयः आधारभूतः विषयः कः,
कुत्र प्रक्षिप्तभागः संलग्नः वर्तते एतत् सर्वं निर्णेतुं इतिहासविदः अथवा अनुसन्धातारः क्लेशम् अनुभवन्ति स्म। वयं जानीमः प्राचीनकाले अत्र एकं चित्रमस्ति, भवन्तः पश्यन्तु। ताडपत्रेषु लिखितम् अत्र मया चित्रेषु प्रदर्श्यते, चित्रं पश्यन्तु। ताडपत्रेषु ब्राह्मी लिप्यां लिखितम् इदं पत्रं भवति, मातृका भवति। एकैकस्मिन् प्रदेशे अद्य मया उच्यते तत्र गुप्तानां शासनकाले तत्र ब्राह्मी लिपिः आसीत्, अनन्तरं देवनागरी लिपिः तत्र समागता, परन्तु काश्मीरदेशेषु शारदा लिपिः आसीत्, वङ्गप्रान्ते बेङ्गाली लिपिः, तमिळ्नाडु अनन्तरं केरले ग्रन्थलिपिः, तिगळारी लिपिः कर्णाटके, एवं बह्व्यः लिपयः आसन्। अतः विभिन्नासु लिपिषु लिपिबद्धानां मातृकारूपेण स्थितानां मैन्युस्क्रिप्ट् रूपेण स्थितानां हस्तलिखितानाम् एकत्रीकरणम्, अध्ययनं, तत्रत्यानां दोषाणां वारणम् एतत् सर्वम् अत्यन्तं कष्टमासीत्। क्वचित् महाभारतस्य उल्लेखः मया किमर्थं क्रियते इत्युक्ते यावन्तः पाठभेदाः अथवा यावत्यः मातृकाः महाभारतस्य उपलब्धाः प्रायः इतरेषां ग्रन्थानां, शास्त्रीयग्रन्थानां वा इतरेषां काव्यानां वा नैव उपलब्धाः, अथवा यावन्तः काव्यग्रन्थानां व्यासविरचितं मूलमहाभारतं किम्, अथवा व्यासविरचिते महाभारते मूलमहाभारते कति श्लोकाः सन्ति, एतत् सर्वं मुद्रणावसरे प्रिंटिंग प्रेस यदागतं, मुद्रणयन्त्रं यदागतं तदानीम् अत्यन्तं क्लिष्टमासीत्। अत्र पश्यन्तु, भवन्तः जागरूकतया पश्यन्तु, अत्र रन्ध्रं जातमस्ति। ताडपत्रेषु वा अग्रे अस्ति, भोजपत्रेषु वा यदपि शारदा स्क्रिप्ट मध्ये लिखितम् अत्र अस्ति, चित्रं पश्यन्तु। बहूनि अस्माकं किमुच्यते प्राचीन वाङ्मयस्य परिरक्षणार्थम् अस्माकं पूर्वजैः ये प्रविधयः प्रयुक्ताः ते सर्वेपि प्रविधयः शाश्वतिकाः नासन्, क्षणिकाः आसन्, अथवा अस्माकं पूर्वजानाम् एतादृशेषु विषयेषु आसक्तिः नासीत् क्वचित्। यतः शास्त्रं मस्तिष्के भवतु न तु पुस्तके। पुस्तकस्थां विद्यां न शंसन्ति स्म अस्माकं पूर्वजाः, मस्तकस्थां विद्याम् अस्माकं पूर्वजाः प्रशंसन्ति स्म, न तु पुस्तकस्थां विद्यां। तर्हि बहुत्र मातृकाः नष्टरूपेण कृमिभिः, कीटैः, पशुभिः, जन्तुभिः भक्षिताः, अर्धभक्षिताः, अर्धपूर्णरूपेण नष्टाः, केवलं तत्र धूलिरूपेण अपि मातृकाः उपलब्धाः इति श्रूयन्ते। बहवः अस्माकं शास्त्रीयाः ग्रन्थाः ये च ताडपत्रे बहवः ग्रन्थाः नष्टाः कृताः। एकलक्षात्मक श्लोकयुक्तः व्याकरणग्रन्थः इदानीं नास्ति। एवमेव हृदयदर्पणादिग्रन्थाः भट्टनायकादीनां नैव उपलभ्यन्ते। एवं बहवः ग्रन्थाः सन्ति। तत्र अष्टौ शाब्दिकाः इति उच्यन्ते। अद्य आचार्याः आगताः स्युः, तद्विषये तेपि जानन्ति। इन्द्रश्चन्द्रकाशकृत्स्न आपिशलि शाकटायनः इति उच्यते किल। एतेषां सर्वेषामपि ग्रन्थाः क्वचित् एकस्मिन् कालखण्डे ताडपत्रेषु वा भोजपत्रेषु वा लिखिताः स्युः, परन्तु इदानीं ते सर्वेपि ग्रन्थाः न लभ्यन्ते। कारणं नाम अस्माकं पूर्वजैः
शास्त्राणां परिरक्षणाय अथवा लिपिबद्धरूपेण संस्थापनाय ये प्रविधयः प्रयुक्ताः ते शाश्वतिकाः नासन् अथवा परिस्थितेः प्रभावेण कालस्य प्रभावेण ते सर्वेपि ग्रन्थाः अधिकाधिकाः ग्रन्थाः कालकवलिताः अभवन्। एवमेव पल्लव ग्रन्थ स्क्रिप्ट् इति दक्षिणभारते प्रसिद्धं भवति। एवं बह्व्यः लिपयः तत्र वर्तन्ते। एकैका लिपिः भवति। पाठालोचना अथवा पाठसमालोचनात्मकम् अध्ययनं यदस्ति तद् अत्यन्तं कष्टं भवति, कष्टं कार्यं भवति। मातृकाणां सम्पादनमपि कष्टं। मातृका सम्पादनावसरे मया पूर्वमेव उक्तं, वक्ता भवति गुरुः, उपदेष्टा। तत्र श्रोता अथवा ग्राहकः भवति शिष्यः। वक्त्रा क्वचित् वेगेन उक्तं स्यात्, शिष्येण अनवधानवशात् ते सर्वेपि विचाराः यथावत् नैव गृहीताः स्युः। पुनः शिष्यः स्वतः तेषां विचाराणां यां कामपि लिपिम् आश्रित्य लिपिबद्धरूपेण मातृकारूपेण संस्थापयति चेत् चिन्ता नास्ति। सः एतत् कार्यं कर्तुं न शक्नोति, अन्यस्मै सूचयति, तर्हि हस्तात् हस्तं प्रति गता विद्या तद् परिवर्तिता भवेत् अथवा ग्रन्थस्थः विचारः मूलविचारात् परिवर्तितः भवेत्, परिष्कृतः भवेत्, अशुद्धोऽपि भवेत्, वक्तुं न शक्यते। क्वचित् मूलपाठस्य प्रक्षिप्तभागस्य च अध्ययनावसरे भ्रान्तिः भवति संशोधकानाम्, अनुसन्धातॄणाम् अथवा समीक्षकाणां। तर्हि समीक्षितासु मातृकासु एकरूपता बहुत्र न भवति। तत्रापि महाभारतस्य तु बहुत्र भ्रान्तिरेव आसीत् इत्यतः प्रायः शताधिकाः पाठभेदाः एकत्रीकृताः। तद्विषयेपि अग्रे उच्यते। श्रूयते ध्वनिः नैव श्रूयते। मध्ये मध्ये स्खलनं भवति किञ्चित्। एवं वा? आम्। अद्य वृष्टिरपि अधिका आसीत् बहु। तदपि कारणं स्यात्। इदानीं श्रूयते वा? आम् श्रूयते, परन्तु तावती समस्या नास्ति, अतः नाम किञ्चित्। अस्तु, वयं जानीमः अयोध्या, मथुरा, माया, काशी, काञ्ची, अवन्तिका, पुरी, द्वारावती चैव सप्तैता मोक्षदायिकाः। इदानीं प्रश्नः भवति, मातृका सम्पादनावसरे काश्यां वा काञ्च्यां वा पाठशालाः आसन्, मन्दिराणि आसन्, अधुनापि सन्ति, सर्वत्रापि अधुनापि वर्तन्ते। पुनः काशी नरेशः काञ्ची अवन्तिकायां याः कथा भिन्ना एव। काञ्चीतः गतस्य लिपिकारस्य ये दोषाः ते एव दोषाः अवन्तिकातः गतस्य लिपिकारस्य मातृकासु दृश्यन्ते इति वक्तुं न शक्यन्ते। एवञ्च मूलमातृकातः अनुरासु भेदाः भवन्ति। अनन्तरं काञ्ची पुनः शृङ्गगिरितः इति चिन्तयन्ति, अथवा नरेशस्य आस्थानपण्डितस्य आस्थान प्राप्तये
सः काशीमेव गच्छति इति वक्तुं न शक्यते। सः काञ्ची पार्श्वे एव अस्ति किल, मैसूरु पार्श्वे काञ्ची भवति, तमिळ्नाडु कर्णाटक पार्श्वे एव किल। इदानीं काशीं गन्तुं सुमहान् कालः अपेक्षते इति काञ्चीं गत्वा सः किं करोति, पुनः तस्य ग्रन्थस्य अनुलेखनकार्यं करोति। एवं काञ्चीपाठः उपपाठः प्रसिद्धः भवति। एवमेव अवन्तिकायाः कथा, एवमेव पुरी कथा, एवमेव द्वारावती कथा, एवं विभिन्नाः पाठाः भवन्ति, विभिन्नाः मातृकाः भवन्ति, विभिन्नासु लिपिषु लिपिबद्धाः मातृकाः सर्वाः समानाः न भवितुमेव नार्हन्ति। क्वचित् पाठानां केचन भागाः त्यक्ताः भवेयुः, केचन तत्रत्यः यः नरेशः भवति तस्य मनः प्रीतये तत् स्थानीयविषयान् अपि योजयितुं शक्नुवन्ति। एवमपि अस्ति, महाभारतस्य विषये एतदपि उच्यते, तत्र दाक्षिणात्याः याः मातृकाः आसन् तत्र बहवः भागाः, प्रक्षिप्तभागाः दाक्षिणात्यैः संयोजिताः इति उच्यते। द्रौपद्याः वस्त्रापहरणम्, अनन्तरं तत्र भगवतः श्रीकृष्णस्य प्रवेशः, वस्त्रदानादिकं यदस्ति तत्तु मूलमहाभारते नास्ति एव इति कथयन्ति संशोधकाः। सः भागः लिपिकारैः अथवा स्थानीयैः पण्डितैः भक्त्या वा एवं करणेन किं निर्माणावसरे भिन्न भिन्न प्रदेशेषु लिखिताः भिन्न भिन्नासु लिपिषु तत्र आदर्शपूर्णा मातृका का इति निर्णेतुमेव न शक्नुवन्ति। मथुरातः सन्ति, ताः सर्वाः एकत्रीकृत्य कस्मिन् कस्मिन् कालखण्डे इमाः मातृकाः लिखिताः सन्ति इति दृष्ट्वा एकां सूचीं निर्माय ततः प्रत्येकमपि पदं स्वीकृत्य प्रत्येकमपि श्लोकं स्वीकृत्य तस्य विश्लेषणं कृत्वा एकां पट्टिकां विरचय्य अनन्तरं सः आदर्श मातृकायाः निर्धारणं करोति। तदर्थं बह्व्यः पद्धतयः अपि वर्तन्ते। मैनुस्क्रिप्ट् विषये विस्तरेण तत्र अपराजिता मिश्रमहोदया प्रायः पाठयति इति अहं चिन्तयामि। तदानीं भवन्तः विस्तरेण ज्ञातुं शक्नुवन्ति। हर एक देश के हर एक लिपिकार एक जैसे नहीं होते थे ना, जैसा देश वैसा वेश हो जाता था। तर्हि पूर्वं मूलपाठः कश्चन भवति, तर्हि लिपिकारः विद्वान् भवेदेव इति नास्ति नियमः। यतः विद्वांसः ये आसन् अस्माकं पूर्वजाः शास्त्रपण्डिताः, ते लिपिकार्यं तुच्छम् इति परिगणयन्ति स्म। तद् अस्माकं कार्यं नास्ति इति ते चिन्तयन्ति स्म। अतः सामान्यतः अवराः विदुषाम् अपेक्षया ये अवराः आसन् ते लिपि कार्यं कुर्वन्ति स्म। लिपिकाराः लिपिशाला इति एव एका भवति स्म। तत्र महता प्रयासेन एकां मातृकां तत्र दत्वा अनुलेखितुं विद्वान् सूचयति स्म। ते यदि संस्कृतज्ञाः शास्त्रज्ञाः ईषद्वा ज्ञानमस्ति तेषां शास्त्रेषु, तर्हि ते सम्यगेव यथावदेव कुर्वन्ति स्म। क्वचित् ये शास्त्रपण्डिताः लिपिकाराः भवन्ति ते स्वेच्छानुगुणं स्वदेशानुगुणं स्वक्षेत्रविशेषस्य अपि महत्वख्यापनबुद्ध्या तत्र किमपि योजयन्ति स्म। एवमेव स्वशास्त्रस्य स्वसिद्धान्तस्य विषये विद्यमान अन्धप्रीत्यापि कदाचित् ते किं कुर्वन्ति स्म,
मूलपाठं परित्यज्य तत्र योजयन्ति स्म, मूलपाठात् वित्रान् अंशान् परित्यजन्ति स्म, एवं कुर्वन्ति स्म। एवं भवितुमर्हति। अत्र एकं केवलम् उदाहरणं मया दर्शितं। सोऽहम् इति पाठः अस्ति। कश्चित् भगवतः विष्णोः परमभक्तः गत्वा सोऽहम् इति न भवति भोः, दासोऽहम् इति स्यात्। कदाचित् लेखकः, मूललेखकः यः वर्तते अथवा यः वेदान्तशास्त्री वर्तते, सः एकम् अक्षरं त्यक्तवान् स्यात् अथवा लिपिकारः त्यक्तवान् स्यात्, परन्तु अहं तु सम्यगेव लिखामि इति कृत्वा तर्हि दा इति योजयति स्म। अग्रे अपरः पुनः शैवः कश्चित् गच्छति, सः किं करोति, दासोऽहम् इति कथं भवति भोः, सोऽहं भावेन पूजयति इति अस्ति किल, तर्हि सदा सोऽहम् इति सः करोति। एवम् अवन्तिकायां विद्यमानः दासोऽहम् इति करोति, उज्जयिन्यां विद्यमानः सदा सोऽहम् इति करोति, काश्यां विद्यमानः केवलं सोऽहम् इति लिखति मूलपाठं, तर्हि काञ्च्यां विद्यमानः अपरः गत्वा सोऽहमपि न, दासोऽहमपि न, सदा सोऽहमपि न, दासदासोऽहम् इति कुर्यात्। अन्यः कश्चित् गच्छति चेत् तत्र हंसयोगः इति क्वचित् श्रूयते। सोऽहम् इत्यत्र सोऽहं सोऽहम् इति वदन् हंसो हंसोऽहम् इत्येवं पुनरावर्तनक्रमात् सोऽहं सोऽहं भवेन्नूनम् इति योगविदो विदुः इति योगबिन्दौ वा कुत्रचित् अयं श्लोकः तत्र हंसयोगः इति कश्चन अस्ति। तन्नो हंसः प्रचोदयात् इत्यपि श्रुतिवाक्यमपि श्रूयते। तर्हि सोऽहम् इति एकं पदं स्वीकृत्य दासोऽहं, सदासोऽहं, दासदासोऽहं, अदासदासोऽहम् इत्यपि क्वचित् भवितुमर्हति। अदासस्य दासः, निर्विकारस्य ब्रह्मणः, निर्गुणब्रह्मणः प्रतिपादनं भवेत् कदाचित्, तद्विषये इदानीं चर्चा मास्तु, परन्तु एवं भवितुमर्हति। तेन यः मातृका संपादनार्थम् उद्युक्तः अस्ति अथवा विभिन्न पाठानां समीक्षणार्थम् उद्युक्तः अस्ति, सः अवश्यमेव भ्रान्तः भवति। यदि सः विद्वान् अस्ति, कदाचित् सः वास्तविकः अर्थः अस्य पद अथवा वास्तविकं पदं किम् इति अवगन्तुं शक्नोति, परन्तु सर्वत्र एवं कर्तुं शक्यते इति वक्तुमपि न शक्यते। अत्र एकम् उदाहरणं दृश्यते खलु मोनाली मैडम, दिखता है ना मैडम? हाँ ठीक है ठीक है। वक्षः संघट्ट चूर्णी कृत कनक महा भित्ति चैत्योत्थ धूल्या इति तत्र वक्षस्थलस्य संघट्टनेन परस्परं योद्धारौ तत्र मुष्टामुष्टि कुरुतः, तेन उद्गत धूलिः सर्वत्र द्वयोर्मध्ये युद्धं प्रचलति इति। तदानीं वक्षस्थलयोः परस्परं किं भवति, घट्टनं भवति। चम्पूरामायणे सुन्दरकाण्डभागे अयं श्लोकः वर्तते। स एव श्लोकः वक्षः संघट्टचूर्णीकृत कनकमहाभित्ति चैत् इति यः श्लोकः वर्तते, सः एकस्मिन् पाठे एवमस्ति, अन्यस्मिन् पाठे अन्यस्यां मातृकायां रक्षःसंघट्टचूर्णीकृत इति अस्ति। इदानीं पश्यन्तु, वक्षस्थलयोः संघट्टनं भवति, द्वयोः वक्षस्थलयोः परस्परम् आघातः भवति, मुष्टामुष्टि चलति द्वयोर्मध्ये इति चिन्तयन्तु। रक्षःसंघट्टचूर्णीकृत रक्षसाः राक्षसाः, द्वयोः राक्षसयोर्मध्ये युद्धं भवति इत्यपि भवति। तर्हि वक्षःसंघट्टचूर्णीकृत इति कथनेन द्वयोः वीरयोः परस्परं संघट्टनं भवति, वक्षस्थलयोः संघट्टनं भवति इति। द्वयोः राक्षसयोः मध्ये युद्धं भवति इत्यपि अर्थः आगच्छति। एवञ्च वक्षःसंघट्टचूर्णीकृत इति मूलपाठो वा, रक्षःसंघट्टचूर्णीकृत इति मूलपाठो वा,
पाठभेदः अन्यत्र कुत्रचित् किमपि अस्ति वा एतत् सर्वमपि द्रष्टव्यं भवति। अतः मातृकासम्पादनम् अथवा पाठसमालोचनम् इति यदुच्यते तत्सर्वं सामान्यं कार्यं नास्ति। एवं व्याख्यानेषु बहुत्र प्रतिपादनं बहुधा क्रियते, सः अन्यः विषयः। यथा चेतोनलं कामयते मदीयमिति प्रसिद्धम् उदाहरणं वर्तते, तत्तु व्याख्यान विषये उच्यते। परन्तु शब्दानां पदानां श्लोकपङ्क्तीनामेव परित्यागो वा परिपूरणं वा अर्धत्यागो वा अविद्यमानस्य योजनं वा बहुत्र क्रियते इत्यतः तेन मुद्रणावसरे मूलपाठः कः इति आदर्शपाठः कः इति निर्णेतुम् अत्यन्तं क्लेशः भवति। अतः टेक्स्चुअल क्रिटिसिजम् इति यत् कार्यं भवति पाठालोचना अथवा पाठसमालोचनम् इति, तद् अत्यन्तं कठिनं कार्यं भवति। मातृकानां संशोधनं समीक्षणम् अत्यन्तं कठिनं कार्यं वर्तते। एतद्विषये भवन्तः अग्रेपि तदपि एकं पत्रं पार्थक्येन वर्तते इत्यतः भवन्तः तद्विषये अग्रे ज्ञातुं शक्नुवन्ति। तर्हि पूर्वं मातृकासम्पादनार्थं कीदृशी व्यवस्था आसीत् गुरुशिष्यपरम्परायाम्, अस्माकं पूर्वजानां लेखनविषये अनासक्तिरासीत् बहुत्र। तत्र तत्र मठेषु मन्दिरेषु प्राचीनेषु भवनेषु तत्र तत्र मातृकाः अद्यापि लभ्यन्ते। तासां प्राच्योन्नतकलाशालासु संस्कृतगुरुकुलेषु तत्र तत्र याः मातृकाः लभ्यन्ते, सर्वत्र प्रायः तासां मातृकाणाम् उपलब्धिः नास्ति। याः मातृकाः उपलभ्यन्ते तासु एकरूपता अपि नास्ति। इदानीं प्रश्नः आगच्छति महाभारतस्य। महत्वात् भारवत्वाच्च महाभारतमुच्यते इति। किमर्थं महाभारतस्य उल्लेखः अत्र कृतः? भवतां पाठ्यक्रमे महाभारतस्य विषये मातृकासम्पादनम् अथवा पाठसमालोचनात्मकम् अध्ययनम् इत्यत्र किमर्थं महाभारतस्य उल्लेखः कृतः इत्युक्ते, यावन्तः पाठभेदाः, यावन्तः प्रक्षिप्ताः भागाः, यावन्तः श्लोकभेदाः महाभारतस्य विषये दृष्टाः, प्रायः वैदिकवाङ्मयस्य अन्यस्य कस्यापि ग्रन्थस्य अथवा रामायणादीनाम् अन्येषां काव्यानां मूलपाठनिर्धारणावसरे आदर्शपाठनिर्धारणावसरे क्लेशः नाभूत्। परन्तु महाभारतस्य निर्णयावसरे प्रायः 57 इयर्स् अभवत् इति अहं चिन्तयामि। 1919 तः आरभ्य 1954 वा 57 पर्यन्तं इदमेव कार्यं जातं। तत्र प्रधानं भवति भण्डार्कर् ओरियेण्टल् रिसर्च् इन्स्टिट्यूट् इति यत् पुणे मध्ये महाराष्ट्रे वर्तते। अत्रत्यं यत् कार्यं वर्तते अधुनापि अविच्छिन्नरूपेण मातृकाणां परिरक्षणं, शोधकर्तॄणां कृते मार्गदर्शनं तत्र भवति। अवश्यं मातृकाम् अधिकृत्य यदि कश्चित् अनुसन्धानकार्यं करोति, पाठसमीक्षात्मकम् अध्ययनं करोति, तर्हि तेन तु अवश्यं द्रष्टव्यमेव भवति। अस्माकं भूतपूर्वकुलपतयः वेम्पटिकुटुम्बशास्त्रिणः सम्प्रति तत्र प्रधान संयोजकरूपेण वा कुलपतिरूपेण वा तत्र वर्तन्ते इति यावदहं जानामि। एवमेव राधावल्लभत्रिपाठिवर्याः अपि तेपि अस्माकं भूतपूर्वकुलपतयः सन्ति। तेपि अत्र भण्डार्कर् ओरियेण्टल् रिसर्च् इन्स्टिट्यूट् इत्यत्र सम्बद्धाः वर्तन्ते। केन्द्रीय संस्कृत विश्वविद्यालय पक्षतः अपि प्रभूतम् अनुदानम् अस्यै शोधसंस्थायै दीयते इति अहं स्मरामि। यतः अस्माकं नोडल एजेन्सी इति उच्यते सेंट्रल संस्कृत यूनिवर्सिटी इति यः विश्वविद्यालयः वर्तते अस्माकम्। अस्तु, तर्हि अस्याः प्रतिष्ठापकः, शोधसंस्थायाः प्रतिष्ठापकः यः वर्तते रामकृष्ण गोपाल भण्डार्कर् इति। कालान्तरे तस्य नाम्ना एव भण्डार्कर् इन्स्टिट्यूशन् इति प्रसिद्धं वर्तते। सम्पूर्ण भारते
तत्र प्राचीन संस्कृत प्राकृत मातृकाणां बृहत् भाण्डागारः भवति। इयं शोधसंस्था प्राच्य शोधसंस्था भवति भण्डार्कर् इति। अस्य महोदयस्य चित्रमस्ति, रामकृष्ण गोपाल भण्डार्कर् इति। महान् विद्वान् आसीत्। अस्य परिश्रमेण महाभारतस्य पाठसमालोचनात्मक संस्करणम् इति यदुच्यते तस्य सूत्रधारः भवति रामकृष्ण गोपाल भण्डार्कर् महोदयः। तदनन्तरं तदुत्तरवर्ती भवति विष्णु सीताराम सुखथणकर् इति महोदयः यः वर्तते, तत्र निर्देशकरूपेणापि कार्यमकरोत् इति। अस्य महद्योगदानं भवति क्रिटिकल स्टडीज इन द महाभारत इत्यत्र अस्यापि महद्योगदानं भवति। वयं जानीमः आधुनिक भारते आंग्लेयानां शासन संदर्भे भारते भारतीय शिक्षायाम् आमूलचूलं परिवर्तनं सञ्जातम् इति। आंग्लेयानां पद्धतयः सर्वाः योग्याः इति वा गुणगणभूयिष्ठाः वा इति नोच्यन्ते, परन्तु पाठसमालोचनात्मकम् अथवा पाठसमालोचना इति यदुच्यते, पाठसमालोचनम् इति वा, तत्तु आंग्लेयानामेव वर्तते। आंग्लेयानामेव सा तु आंग्लेयानामेव पद्धतिः वर्तते। एतादृशी पद्धतिः पूर्वं भारते नासीत् इति उच्यते, परन्तु अत्र गुणाः एव अधिकाः इत्यतः गुणेषु यत्नः पुरुषेण कार्यो इति उच्यते किल। अतः अस्माकं ये भण्डार्कर् प्रभृतिभिः विष्णु सीताराम सुखथणकर् प्रभृतिभिः महाभारतस्य विषये अधिकं ध्यानं दत्तं। पुनश्च भारते विभिन्नेषु पुस्तकालयेषु मातृकारूपेण महाभारतस्य बहवः पाठवेदाः आंग्लैः अपि दृष्टाः। तर्हि महाभारतस्य पाठवेदाः तावन्तः आसन्, एकः पाठः अथवा एकस्यां मातृकायां लिपिबद्धं महाभारतम्, अन्यस्यां मातृकायां लिपिबद्धात् महाभारतात् भिन्ना एव भवति स्म। तर्हि तादृश्यः मातृकाः शताधिकाः एकत्रीकृताः आसन्। तर्हि परन्तु एतादृशी समस्या इतरेषां ग्रन्थानां नासीत् इत्यतः महाभारतस्य विषये तेषां कथमपि एकस्य आदर्शपूर्णस्य मूलपाठयुक्तस्य अध्ययनं कर्तव्यम् इति तैः सङ्कल्पः कृतः। पाश्चात्यदेशेषु इयं परम्परा टेक्स्चुअल क्रिटिसिजम् इति या परम्परा वर्तते सा अत्यन्तं प्रसिद्धा, न तु भारते। मया पूर्वमेव उक्तं, ते किं कुर्वन्ति स्म, विभिन्नेषु ये लभ्यन्ते पाठाः मातृकासु तान् सर्वान् पाठान् एकत्रीकृत्य अशुद्धपाठान् निवार्य शुद्धपाठानाम् आवलिं निर्माय पुनः तेषु प्राप्तेषु पाठेषु मूलपाठः कः इति निर्धारणं कृत्वा तदर्थमपि काचित् पद्धतिः वर्तते। मैनुस्क्रिप्ट् विषये यदा विस्तरेण पाठः भवति तदानीं भवन्तः ज्ञातुं प्रभवन्ति, अन्यथा अहमेव एकां पद्धतिं पीपीटी माध्यमेन प्रदर्शयिष्यामि। यदा मुद्रणयन्त्रम् आविष्कृतं तदानीम् एकः निर्णायकपाठः महाभारतस्य भवतु इति सङ्कल्पः कृतः। परन्तु क्लेशः आसीत्। भोजपत्रेषु ताडपत्रेषु क्षतिग्रस्ताः ये पाठाः लब्धाः, पुनश्च ये मूलपाठाः इति निर्धारिताः आसन् तेषु बहूनि पुटानि अथवा पत्राणि अदृश्यतां गतानि आसन्, नष्टानि आसन्।
पुनश्च केचन लिपिकाराः अलब्धान् भागान् संयोजयितुम् अपेक्षितं सामर्थ्यं न धरन्ति स्म। कल्पनामात्रेण योजनं तु न शक्यते, यतः क्वचित् तदपि कृतं। लिपिकाराणां काल्पनिककथाः अपि बहुत्र सन्निविष्टाः इति श्रूयन्ते। महाभारते अपि बह्व्यः कथाः, उपकथाः, उपोपकथाः अपि संयोजिताः इति श्रूयन्ते। किमर्थमुच्यते इत्युक्ते महाभारते कति श्लोकाः सन्ति इत्युक्ते वयं वदामः एकलक्षात्मकः एकलक्षसङ्ख्याकाः श्लोकाः महाभारते वर्तन्ते, परन्तु 75-76,000 एव श्लोकाः मूलमहाभारतात् प्राप्ताः। तर्हि आदर्श पाठः यः निर्धारितः वर्तते महाभारतस्य, तत्र एकलक्षसङ्ख्याकाः श्लोकाः न वर्तन्ते, 25% नास्ति एव। तर्हि तद् 25% यः भागः वर्तते सः भागः अग्रे संयोजितः इति श्रूयते। मध्ये मध्ये कुत्रचित् सः भागः कुत्र काञ्च्यां वियोजितः वा, काञ्चीपुर्यां वियोजितः वा, अवन्तिकायां योजितः वा, उज्जयिन्यां वियोजितः वा इति वक्तुं न शक्यते। पञ्चमे शताब्दौ क्रिस्तोः परं पञ्चमे शताब्दौ तत्र काश्याम् एकस्य वस्तुनिष्ठस्य पाठस्य संस्करणस्य निर्धारणं केचन विद्वांसः कृतवन्तः। तर्हि गुप्तकाले इति उच्यते, गुप्तानां शासनकाले इति उच्यते। तर्हि गुप्तानां शासनकालात् पूर्वं, बहु पूर्वं, 1000 वर्षेभ्यः पूर्वं स्यात् महाभारतस्य रचना कृता स्यात्। क्रिस्तोः पूर्वं महाभारतस्य रचना जाता इत्यत्र कोऽपि सन्देहः नास्ति। क्रिस्तोः परम् अस्माभिः यः मूलपाठः निर्धारितः, तन्मध्ये 1000 वर्षाभ्यन्तरे कति परिवर्तनानि जातानि इति देवः एव जानीति। परन्तु गुप्तकालादारभ्य टेक्स्चुअल क्रिटिसिजम् आरब्धम् इति उच्यते। तदानीं देशस्य विभिन्नेषु प्रान्तेषु विद्यमानाः संस्कृतपण्डिताः, राजानः, राजसभायां विद्यमानाः आस्थानपण्डिताः स्वीयान् लिपिकारान् तत्र सम्प्रेष्य तमिलनाडु के कांचीपुरम का एक, दूसरा मालव के उज्जैन का लिपिकार इति एकैकस्मात् प्रदेशात् एकैकः तत्र गत्वा, तत्र जेराक्स् नास्ति, हस्तेन विलिख्य आगच्छति स्म, आगतवान् स्यात्। तर्हि पुनः पुर्याम् अथवा कांची नगरं परितः विद्यमानानि यानि उपनगराणि सन्ति अथवा पार्श्वस्थानि यानि राज्यानि सन्ति, तत्रत्याः लिपिकाराः काशीम् अगत्वा, वाराणसीम् अगत्वा, काञ्चीमेव गत्वा तत्रैव यः लिपिकारः काशीं गत्वा अनुलेखनं कृत्वा आगतवान्, तामेव लिपिम् आश्रित्य अथवा तमेव पाठम् आश्रित्य पुनः लिखति। एवञ्च काश्यां विद्यमानस्य मूलपाठस्य लिपिः अन्या। काञ्चीपुरीतः यः गतः वर्तते लिपिकारः, तेन कदाचित् ग्रन्थलिपिः उपयुक्ता स्यात्। पुनः मैसूरतः यः गच्छति आस्थानपण्डितः अथवा लिपिकारः, लिपिशालायां विद्यमानः लिपिकारः, सः तिगळारी लिपियां लिखितवान् स्यात् महाभारतम्। एवं एतादृशाः पाठभेदाः महाभारतस्य शताधिकाः लब्धाः। शताधिकेषु सत्सु शताधिकेषु पाठभेदेषु 10 तत्र आधाररूपेण स्वीकृताः। एवं आधाररूपेण स्वीकृत्य तैः एकः आदर्शपूर्णः महाभारतस्य पाठ्यभागः प्रकाशितः। तत्र यावन्तः पाठभेदाः दृष्टाः 10 प्रधानाः, ते सर्वेपि तैः उल्लिखिताः आसन्। लिपि सदैव बदलती रहती है। एक शताब्दी की लिपि और दूसरी के बीच अंतर आ जाता है, और एक क्षेत्र से दूसरे क्षेत्र के बीच भी अंतर आ जाता है। जब गुप्त काल में महाभारत को लिखा गया होगा तब गुप्त ब्राह्मी लिपि प्रचलित थी, उसके बाद देवनागरी, उसके बाद शारदा, बंगाली, ग्रंथलिपि, तिगड़ारी एवं
बह्व्यः लिपयः प्रसिद्धाः आसन् तत्र तत्र देशे। अतः एकरूपता सम्पादनम् अत्यन्तं कठिनं कार्यमासीत्। पुनः समीक्षकः अपि लिपिविद् भवेत्, लिपिज्ञानं तस्यापि भवेत्, नो चेत् कष्टमासीत्। तर्हि सम्पूर्णदेशे यावत्यः पाण्डुलिपि इति उच्यते किल, मात्रकाः लभ्यन्ते, तासां सर्वासाम् एकत्रीकरणं, क्रमबद्धरूपेण तासां संयोजनं, पुनः का मात्रका कस्मिन् काले कस्मिन् प्रदेशे कस्मिन् सन्दर्भे कस्मिन् संवत्सरे कस्यां तिथौ प्रकाशितः इत्यस्य तालिका निर्माणं, पुनः एताः सर्वाः मात्रकाः एकत्रीकृत्य एतासु मात्रकासु कति शाखाः वंशाः वंशानुगुणं कथं विभक्ताः सन्ति एताः मात्रकाः, उपशाखाः कति सम्पन्नाः। मया उक्तं किल, कालान्तरे मैसूरुतः काशीं न गताः, काञ्चीं गत्वा तत्रत्यामेव काशीतः समागतस्य पाठमेव पुनः अनुद्य गच्छन्ति, अनुविलिख्य गच्छन्ति, विलिख्य गच्छन्ति हस्तेन इति मया पूर्वमेव उक्तम्। अनेन बहवः भेदाः भवन्ति। एतत् सर्वमपि परिलक्ष्य कस्मिन् सन्दर्भे कस्मिन् देशे कस्मिन् संवत्सरे पाठाः लिखिताः इति विज्ञाय मूलपाठेन मूलपाठस्य समीपवर्ती पाठः कः इत्यस्य निर्धारणं समीक्षकस्य अथवा समालोचकस्य अथवा अनुसन्धातुः प्रधानं कार्यं भवति। इदानीम् आधुनिककाले अपि मैन्युस्क्रिप्ट् अथवा मातृका सम्पादनम् इति अनुसन्धानस्य यः प्रकारः वर्तते अथवा यः विधिः वर्तते, तं विधिम् आश्रित्य यदि कश्चित् अनुसन्धाता अनुसन्धानकार्यं सम्पादयितुम् इच्छति तर्हि तेनापि देशस्य विभिन्नेषु प्रान्तेषु विद्यमानाः न्यूनातिन्यूनं 3 मात्रकाः उपलभ्येरन्। यदि 3 अपि मात्रकाः तस्य ग्रन्थस्य न वर्तन्ते तर्हि सः मात्रका सम्पादनात्मकं शोधकार्यं कर्तुं न शक्नोति इति आधुनिकाः कथयन्ति। मिनिमम 3 मैन्युस्क्रिप्ट्स् यदि लभ्यन्ते तर्हि लिपिः या कापि भवतु, परन्तु तदेव मात्रकाणां विषये उच्यते किल, अजभक्षितभाष्यम् इति महाभाष्यस्य नाम। महाभाष्यस्य रचनात् परम् अजेन तस्य महाभाष्यस्य भक्षणं कृतम्, अवशिष्टभागः एव इदानीम् उपलभ्यते इति तत्र कथा वर्तते। अतः एव महाभाष्यस्य अजभक्षितभाष्यम् इत्यपि उच्यते। तर्हि अस्माकं पूर्वजानां समीपे शास्त्रग्रन्थानां वा परिरक्षणार्थम् उत्कृष्टाः विधयः नासन्। मुद्रणयन्त्राविष्कारात् परम् अस्माकं बहवो हि ग्रन्थाः मुद्रिताः अभवन्, पुस्तकाकारेण बहिरागताः। ये मात्रकारूपेण आसन् शास्त्रीयाः ग्रन्थाः ते सर्वे पुस्तकाकारम् अवाप्नुवन्। तेन अद्यत्वे तु गणकयन्त्रयुगे तु तत्र PDF फाइल् रूपेण अपि आगताः सन्ति। अतः इदानीं परिरक्षणार्थं स्टोरेज् वा संग्रहणार्थम् अस्माकं समीपे वैज्ञानिकी व्यवस्था सुव्यवस्था वर्तते। तर्हि 19 शताब्दौ यदा कार्यम् आरब्धं, समालोचनात्मकसंस्करणस्य आरम्भः महाभारतस्य जातः। 18 पर्वाणि सन्ति महाभारते। 1933 मध्ये 33 शताब्दौ अस्य एकं प्रथमं पर्व बहिरागतं। प्रत्येकमपि पदं स्वीकृत्य तत्र कति पाठभेदाः सन्ति इति विस्तरेण एकस्मिन् श्लोके कति भेदाः सन्ति, कस्मिन् कस्मिन् पाठे भेदाः सन्ति इति तत्र दर्शितम्। टेक्स्ट एज constituted in the critical edition. महाभारते चतुस्सप्तति सहस्रसंख्याकाः श्लोकाः
वर्तन्ते। मूलमहाभारते 74,000 श्लोकाः वर्तन्ते इति तत्र भण्डारकर इन्स्टिट्यूशन् द्वारा रिसर्च इन्स्टिट्यूट द्वारा निर्धारितं वर्तते। एते श्लोकाः प्रामाणिकाः मूलमहाभारतस्य इति। तत्पूर्वमपि एतदपि प्रामाणिकम् इत्येव न उच्यते। लब्धेषु प्रमाणेषु लब्धेषु पाठेषु एकरूपतां सम्पाद्य तत्र ये प्राचीनाः सन्ति तान् सर्वान् दृष्ट्वा एकां पद्धतिम् आश्रित्य तैः अध्ययनं कृतम्। एतस्य यदा 1976 मध्ये यदा अस्य महाभारतस्य एतत् जातं तदानीं राधाकृष्णन् महोदयाः समागताः आसन् इति श्रूयते। भारतस्य प्रथमः उपराष्ट्रपतिः द्वितीयः राष्ट्रपतिः यः आसीत् राधाकृष्णन् महोदयः अस्य उद्घाटनार्थम् आगतः इति श्रूयते। एवञ्च 57 इयर्स् मध्ये एतस्य एकस्य महाभारतस्य प्रायः संस्कृतस्य यस्य कस्यापि ग्रन्थस्य समालोचनात्मकम् अध्ययनम् अथवा पाठसमीक्षात्मकम् अध्ययनार्थम् एतावान् कालः नैव स्वीकृतः यावान् कालः महाभारतस्य आदर्श पाठनिर्धारणार्थं स्वीकृतः इति इत्येतावदेव उक्त्वा अहं विरमामि।